नमस्कारः पत्राचारद्वारा संस्कृतम् इति पाठ्यक्रमस्य द्वितीयसोपानस्य परिचयः इति पुस्तकस्य पञ्चमे पाठे भवतां सर्वेषां स्वागतम् अधुना वयं पञ्चमपाठस्य प्रथमं सुभाषितं पठामः पद्माकरं दिनकरो विकचीकरोति चन्द्रो विकासयति कैरवचक्रवालं नाभ्यर्थितो जलधरोऽपि जलं ददाति सन्तः स्वयं परहिते निहिताभियोगाः अस्मिन् सुभाषिते कठिनपदानि पश्यामः कैरवचक्रवालं चक्रवालं, कैरव चक्रवालं। नाभ्यर्थितो नाभ्यर्थितो अस्य उच्चारणं एवमपि कर्तुं शक्यते न अभ्यर्थितः न अभ्यर्थितः नाभ्यर्थितः इति अस्य उच्चारणं सुलभतया कर्तुं शक्यते एवं जलधरोपि अस्य जलधरः अपि जलधरः अपि जलधरोपि इति अस्य सुलभ उच्चारणं भवति एवं निहिताभियोगाः अस्य कथम पश्यन्तु निहिता अभियोगाः कथम निहिता अभियोगाः इति अस्य पदस्य विभागः भवति मेलयित्वा निहिता अभियोगाः इति अस्य उच्चारणं भवति अधुना अस्य सुभाषितस्य पदविभागं पठामः पद्माकरं दिनकरः विकचीकरोति चन्द्रः विकासयति कैरवचक्रवालं न अभ्यर्थितः जलधरः अपि जलं ददाति सन्तः स्वयं परहिते निहित अभियोगाः इति अस्य सुभाषितस्य पदविभागः वर्तते अधुना अन्वयक्रमं पठामः दिनकरः पद्माकरं विकचीकरोति चन्द्रः कैरवचक्रवालं विकासयति जलधरः अपि न अभ्यर्थितः जलं ददाति सन्तः परहिते स्वयं निहिताभियोगाः भवन्ति इति अस्य सुभाषितस्य अन्वयक्रमः वर्तते अधुना हिन्दीभाषया प्रतिपदार्थं पठामः दिनकरः सूर्यः करोति खिलता है पद्माकरम कमलों के सरोवर को अर्थात, कमलों को चंद्रह चंद्र चंद्र विकसित करता है श्वेत कमलों के समूह को जलधर बादल न अपि प्रार्थना के बिना ही ददाती देता है अथुना सुभाषितस्य हिंदी भाषया तात्पर्य पठा सूर्य कमलों को खिलाता है चंद्र श्वेत कमलों को विकसित करता है बादल बिना मांगे ही पानी देता है सज्जन लोग अपने आप ही दूसरों का हित करने के कामों में लगे रहते हैं अस्म अब सुभाषित पद विभाग अन्वयक्रमश्च दृष्ट अधुना असभाषित संस्कृत भाषा तात्पर्य पठा एक सुभाषित सत्षाण विषय कथयति सत्पुरुषाः स्वयमेव अन्येषां हितं कुर्वन्ति इति अस्य सुभाषितस्य प्रतिपाद्यविषयः वर्तते यथा सूर्यः स्वयमेव कमलानि विकासयति अर्थात् कमलानां विकासं करोति यथा चन्द्रः श्वेतकमलानि विकासं करोति यथा च मेघः स्वयमेव अस्मभ्यम् अथवा अस्माकं कृते जलं ददाति याचनां विना एव जलं ददाति तथा एव साक्षात् सत्पुरुषाः याचनां विना एव अन्येषाम् उपकारं कुर्वन्ति इति अस्य सुभाषितस्य तात्पर्यार्थः वर्तते अधुना अग्रिमं सुभाषितं पठामः आरभन्तेऽल्पमेवाज्ञाः कामं भवन्ति च महारम्भाः कृतधियः तिष्ठन्ति च निराकुलाः अस्मिन् सुभाषिते विद्यमानानां कठिनपदानाम् उच्चारणं कुर्मः आरभन्ते अल्पमेवाज्ञाः इति प्रथमपादम् अस्ति अस्य उच्चारणम् एवमपि कर्तुं शक्यते आरभन्ते अल्पम् एव अज्ञाः इति अस्य विभागः भवति कथम् आरभन्ते अल्पम् एव अज्ञाः इति अस्य विभागः भवति अनेन सुलभतया उच्चारणं कर्तुं शक्यते अन्यद्वर्तते महारम्भाः महा आरम्भाः महारम्भाः इति अस्य उच्चारणं भवति अधुना अस्य सुभाषितस्य पदविभागं पठामः आरभन्ते अल्पम् एव अज्ञाः कामं व्यग्राः भवन्ति च महारम्भाः कृतधियः तिष्ठन्ति च निराकुलाः इति अस्य सुभाषितस्य पदविभागः वर्तते अधुना अस्य सुभाषितस्य अन्वयक्रमं पठामः अग्न्याः अल्पमेव आरभन्ते कामं व्यग्राः च तध महारंभाकुलाषं अयित अन्वयक्रम वर्त अधुना सुभाषित अस्य हिंदी भाषा प्रतिपदार्थ पठा अज्ञा अज्ञानी लोग आरभंते करते हैं अल्पमें छोटा सा ही कार्य अर्थात कार्य व्यग्राह भवन्ति च चिंताग्रस्त हो जाते हैं महारंभा बड़े अर्थात कार्यों को आरंभ करने वाले कृतधिया, विद्वान लोग कृतध विद्वान्ोगकुलाषं निश्चिंत रहते हैं अस्य सुभाषितस्य हिंदी भाषया भावा पठा अज्ञानी लोग छोटे से कार्य को आरंभ करके भी बहुत चिंताग्रस्त हो जाते हैं और बड़े कार्यों का आरंभ करने वाले विद्वान लोग निश्चिंत होकर रहते हैं अधुना सुभाषितस्य संस्कृत भाषया तात्पर्यं पठामः एतत् सुभाषितं पण्डितानां पामराणां च भेदः कः इति विषयं कथयति पामराः ये भवन्ति ते लघुकार्यम् आरम्भं कृत्वा चिन्ताग्रस्ताः भवन्ति अर्थात् व्याकुलाः भवन्ति एतत् कार्यं कथं सिद्ध्यति कदा सिद्ध्यति इति विचारं कृत्वा ते सर्वदा व्याकुलाः भवन्ति महापुरुषाः ये भवन्ति महतां कार्याणाम् आरम्भं कृत्वा अपि ते व्याकुलाः न भवन्ति अर्थात् चिन्तारहिताः भवन्ति इति अस्य सुभाषितस्य तात्पर्यार्थः वर्तते